ॐ देवी कालरात्र्यै नमः। एकवेणी जपाकर्ण पुरा नग्ना खरा स्थिता। लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी। वामपादोल्लसल्लोह लताकण्टकभूषणा। वर्धना मूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवदना घोरां मुक्तकेशी चतुर्भुजां कालरात्रिं करालिं का दिव्यां विद्युन्मालाविभूषितां। दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम्। अभयं वरदां चैव दक्षिणोद्भागः पार्णिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा। घोरदंशकरालास्यां पीनोन्नतपयोधरां। सुखप्रपन्नवदना स्मेरान्नसरोरुहाम्। एवं सचियन्तयेत कालरात्रीं सर्वकां समृद्धिदां। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती। कालमाता कलिदर्पघ्नी कामदीशकुपान्विता। कामबीजजपानन्दा कामबीजस्वरूपिणी। कुमतिघ्नी कुलीनर्ती नाशिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी। कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि। ललाटे सततं पातु तुष्टग्रहनिवारिणी। रसनां पातु कौमारी भैरवी चक्षुषोर्भम। कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी। वर्जितानि तु स्थानि यानि च कवचेन हि। तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पुरा नग्ना खरा स्थिता। लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी। वामपादोल्लसल्लोह लताकण्टकभूषणा। वर्धना मूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवदना घोरां मुक्तकेशी चतुर्भुजां। कालरात्रिं करालिं का दिव्यां विद्युन्मालाविभूषितां। दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम्। अभयं वरदां चैव दक्षिणोद्भागः पार्णिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा। घोरदंशकरालास्यां पीनोन्नतपयोधरां। सुखप्रपन्नवदना स्मेरान्नसरोरुहाम्। एवं सचियन्तयेत कालरात्रीं सर्वकां समृद्धिदां। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती। कालमाता कलिदर्पघ्नी कामदीशकुपान्विता। कामबीजजपानन्दा कामबीजस्वरूपिणी। कुमतिघ्नी कुलीनर्ती नाशिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी। कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि, ललाटे सततं पातु दुष्टग्रहनिवारिणी, रसनां पातु कौमारी भैरवी चक्षुषोर्भमा, कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी, वर्जितानि तु स्थानि यानि च कवचेन हि, तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पुरा नग्ना खरा स्थिता, लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी, वामपादोल्लसल्लोह लताकण्टकभूषणा, वर्धना मूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी, या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवदना घोरां मुक्तकेशी चतुर्भुजां कालरात्रिं करालिं का दिव्यां विद्युन्माला विभूषितां, दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम्, अभयं वरदां चैव दक्षिणोद्भागः पार्णिकां मम, महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा, घोरदंशकरालास्यां पीनोन्नतपयोधरां, सुखप्रपन्नवदना स्मेरान्नसरोरुहाम्, एवं सचियन्तयेत कालरात्रीं सर्वकां समृद्धिदां। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती, कालमाता कलिदर्पघ्नी कामदीशकुपान्विता, कामबीजजपानन्दा कामबीजस्वरूपिणी, कुमतिघ्नी कुलीनर्ती नाशिनी कुलकामिनी, क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी, कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि, ललाटे सततं पातु दुष्टग्रहनिवारिणी, रसनां पातु कौमारी भैरवी चक्षुषोर्भमा, कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी, वर्जितानि तु स्थानि यानि च कवचेन हि, तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पुरा नग्ना खरा स्थिता, लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी, वामपादोल्लसल्लोह लताकण्टकभूषणा, वर्धना मूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी, या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवदना घोरां मुक्तकेशी चतुर्भुजां, कालरात्रिं करालिं का दिव्यां विद्युन्माला विभूषितां, दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम्, अभयं वरदां चैव दक्षिणोद्भागः पार्णिकां मम, महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा, घोरदंशकरालास्यां पीनोन्नतपयोधरां, सुखप्रपन्नवदना स्मेरान्नसरोरुहाम्, एवं सचियन्तयेत कालरात्रीं सर्वकां समृद्धिदाम्। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती। कालमाता कलिदर्पघ्नी कामदीशकुपान्विता। कामबीजजपानन्दा कामबीजस्वरूपिणी। कुमतिघ्नी कुलीनर्ती नाशिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी। कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि। ललाटे सततं पातु दुष्टग्रहनिवारिणी। रसनां पातु कौमारी भैरवी चक्षुषोर्भमा। कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी। वर्जितानि तु स्थानि यानि च कवचेन हि। तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पुरा नग्ना खरा स्थिता। लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी। वामपादोल्लसल्लोह लताकण्टकभूषणा। वर्धनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवदना घोरां मुक्तकेशी चतुर्भुजां। कालरात्रिं करालिं का दिव्यां विद्युन्माला विभूषितां। दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम्। अभयं वरदां चैव दक्षिणोद्भागः पार्णिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा। घोरदंशकरालास्यां पीनोन्नतपयोधरां। सुखप्रपन्नवदना स्मेरान्नसरोरुहाम्। एवं सचियन्तयेत कालरात्रीं सर्वकां समृद्धिदाम्। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती। कालमाता कलिदर्पघ्नी कामदीशकुपान्विता। कामबीजजपानन्दा कामबीजस्वरूपिणी। कुमतिघ्नी कुलीनर्ती नाशिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी। कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि। ललाटे सततं पातु दुष्टग्रहनिवारिणी। रसनां पातु कौमारी भैरवी चक्षुषोर्भमा। कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी। वर्जितानि तु स्थानि यानि च कवचेन हि। तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पुरा नग्ना खरा स्थिता। लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी। वामपादोल्लसल्लोह लताकण्टकभूषणा। वर्धनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवदना घोरां मुक्तकेशी चतुर्भुजां। कालरात्रिं करालिं का। दिव्यां विद्युन्मालाविभूषितां दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोद्ध्वागः पार्णिकां मम महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा घोरदंशकरालास्यां पीनोन्नतपयोधरां सुखप्रपन्नवदना स्मेरान्नसरोरुहाम् एवं सचियन्तयेत कालरात्रीं सर्वकां समृद्धिदां ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पघ्नी कामदीशकुपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनर्ती नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि ललाटे सततं पातु तुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी वर्जितानि तु स्थानि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पुरा नग्ना खरा स्थिता लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवदना घोरां मुक्तकेशी चतुर्भुजां कालरात्रिं करालिं का दिव्यां विद्युन्मालाविभूषितां दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोद्ध्वागः पार्णिकां मम महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा घोरदंशकरालास्यां पीनोन्नतपयोधरां सुखप्रपन्नवदना स्मेरान्नसरोरुहाम् एवं सचियन्तयेत कालरात्रीं सर्वकां समृद्धिदां ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पघ्नी कामदीशकुपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनर्ती नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि ललाटे सततं पातु तुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी वर्जितानि तु स्थानि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पुरा नग्ना खरा स्थिता लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी। वामपादोल्लसल्लोह लताकण्टकभूषणा। वर्धना मूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवदना घोरां मुक्तकेशी चतुर्भुजां कालरात्रिं करालिं का दिव्यां विद्युन्मालाविभूषितां। दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम्। अभयं वरदां चैव दक्षिणोद्भागः पार्णिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा। घोरदंशकरालास्यां पीनोन्नतपयोधरां। सुखप्रपन्नवदना स्मेरान्नसरोरुहाम्। एवं सचियन्तयेत कालरात्रीं सर्वकां समृद्धिदां। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती। कालमाता कलिदर्पघ्नी कामदीशकुपान्विता। कामबीजजपानन्दा कामबीजस्वरूपिणी। कुमतिघ्नी कुलीनर्ती नाशिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी। कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि। ललाटे सततं पातु तुष्टग्रहनिवारिणी। रसनां पातु कौमारी भैरवी चक्षुषोर्भम। कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी। वर्जितानि तु स्थानि यानि च कवचेन हि। तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पूरा नग्ना खरा स्थिता। लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी। वामपादोल्लसल्लोह लताकण्टकभूषणा। वर्धना मूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवदना घोरां मुक्तकेशी चतुर्भुजां। कालरात्रिं करालिं का दिव्यां विद्युन्मालाविभूषितां। दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम्। अभयं वरदां चैव दक्षिणोद्भागः पार्णिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा। घोरदंशकरालास्यां पीनोन्नतपयोधरां। सुखप्रपन्नवदना स्मेरान्नसरोरुहाम्। एवं सचियन्तयेत कालरात्रीं सर्वकां समृद्धिदां। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती। कालमाता कलिदर्पघ्नी कामदीशकुपान्विता। कामबीजजपानन्दा कामबीजस्वरूपिणी। कुमतिघ्नी कुलीनर्ती नाशिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी। कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि। ललाटे सततं पातु तुष्टग्रहनिवारिणी। रसनां पातु कौमारी भैरवी चक्षुषोर्भमा। कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी। वर्जितानि तु स्थानि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पुरा नग्ना खरा स्थिता। लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी। वामपादोल्लसल्लोह लताकण्टकभूषणा। वर्धना मूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवदना घोरां मुक्तकेशी चतुर्भुजां कालरात्रिं करालिं का दिव्यां विद्युन्माला विभूषितां। दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम्। अभयं वरदां चैव दक्षिणोद्भागः पार्णिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा। घोरदंशकरालास्यां पीनोन्नतपयोधरां। सुखप्रपन्नवदना स्मेरान्नसरोरुहाम्। एवं सचियन्तयेत कालरात्रीं सर्वकां समृद्धिदां। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती। कालमाता कलिदर्पघ्नी कामदीशकुपान्विता। कामबीजजपानन्दा कामबीजस्वरूपिणी। कुमतिघ्नी कुलीनर्ती नाशिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी। कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि। ललाटे सततं पातु तुष्टग्रहनिवारिणी। रसनां पातु कौमारी भैरवी चक्षुषोर्भमा। कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी। वर्जितानि तु स्थानि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पुरा नग्ना खरा स्थिता। लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी। वामपादोल्लसल्लोह लताकण्टकभूषणा। वर्धना मूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवदना घोरां मुक्तकेशी चतुर्भुजां। कालरात्रिं करालिं का दिव्यां विद्युन्माला विभूषितां। दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम्। अभयं वरदां चैव दक्षिणोद्भागः पार्णिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा। घोरदंशकरालास्यां पीनोन्नतपयोधरां। सुखप्रपन्नवदना स्मेरान्नसरोरुहाम्। एवं सचियन्तयेत कालरात्रीं सर्वकां समृद्धिदां। ह्रीं कालरात्रि श्रीं कराली च। क्लीं कल्याणी कलावती कालमाता कलिदर्पघ्नी कामदीशकुपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनर्ती नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि ललाटे सततं पातु दुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भमा कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी वर्जितानि तु स्थानि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। इति श्रीदेवी कालरात्रि स्तोत्रम् एवं कवचं सम्पूर्णम्।